ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र शतप्रयत्ने इति आदौ धातुः पठितः। नाम अस्य लुट आरभ्यरूपाणि यानि अवशिष्यन्ते स्म तान्युक्तानि। तदनन्तरं बधसंयमने, ततः पूरणे, ततः ऊर्जबलप्राणनयोः, ततः पक्षपरिग्रहे, ततः वर्णप्रेरणे इति एते धातवः अस्माभिः पठिताः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। परतीति उदोष्ठ्यपूर्वस्य इत्युत्तन्न भवति, पराभ्यां गुणवृद्धिभ्यां बाधातिति भावः, ऊर्जबलेति सन्वल्लघुनिचङ्परेण ग्लोपे इति सूत्रं द्वेधा व्याख्यातं प्राक्। तत्र चङि नन्द्राः इति निषेधात्। जि इति णिजन्तस्य द्वित्वे उत्तरखण्डे चङ्परेणौ लघोरभावात्। प्रथमव्याख्याने अभ्यासस्य तथाविधलघुपरकत्वविरहात् सन्वत्वविरहान्नाभ्यासदीर्घः और्जिजत्। ततः उक्तं द्वितीयव्याख्याने तु चङ्परेणौ यदङ्गम् ऊर्ज इत्येतत् तदीयस्य अभ्यासस्य चङमादाय वाणिचं लुप्तम् आदाय वा लघुपरकत्वात् अभ्यासस्य दीर्घः और्जीजत् इति रूपे भेदः अत्र दृष्टः एव। ततः उक्तम् एवमेव एवं जातीयकेषु द्रष्टव्यं। नाम अग्रेपि यदि एतादृशः प्रसङ्गः उपस्थितः भवति तत्रापि एवं रीत्या द्रष्टव्यम्, अवगन्तव्यम् इति। एवं खलु। ततः तत्र अग्रे पठनीयमस्ति। अयं चतुर्थः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अधुना तावत् चुरादिप्रकरणस्यास्य पञ्चमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र पञ्चमे अस्मिन् पाठे अग्रिमः धातुः द्रष्टव्यः। गतपाठे वर्ण इति धातोः रूपाणि उक्तानि। अयं तदेव प्रेरणार्थकः धातुः वर्ण इति धातुः दृष्टः। अधुना तावत् चूर्ण इति धातोः विषये पश्यामः। तत्र लटि तु कथयामः, परन्तु व्याख्याता मूले इतोपि किमुच्यते, वर्णने इत्येके। नाम वर्ण इति धातुः वर्णनार्थे अपि भवति इति केचन कथयन्ति इति। अस्तु, इदानीं चूर्ण इत्येतस्य रूपाणि वयं कथयेम। तत्र लटि परस्मैपदपक्षे चूर्णयति, चूर्णयतः, चूर्णयन्ति, चूर्णयसि, चूर्णयद्धः, चूर्णयथ, चूर्णयामि, चूर्णयावः, चूर्णयामः। आत्मनेपदपक्षे चूर्णयते, चूर्णयेते, चूर्णयन्ते, चूर्णयसे, चूर्णयेथे, चूर्णयध्वे, चूर्णये, चूर्णयावहे, चूर्णयामहे इति एवं लटिरूपाणि भवन्ति। लिटि तत्र
परस्मैपदपक्षे चूर्णयाञ्चकार चूर्णयाञ्चक्रतुः चूर्णयाञ्चक्रुः चूर्णयाञ्चकर्थ चूर्णयाञ्चक्रतुः चूर्णयाञ्चक्र चूर्णयाञ्चकार चूर्णयाञ्चकर चूर्णयाञ्चकृव चूर्णयाञ्चकृम भुवः अनुप्रयोगे चूर्णयां बभूव चूर्णयां बभूवतुः चूर्णयां बभूवुः चूर्णयां बभूविथ चूर्णयां बभूवथुः चूर्णयां बभूव चूर्णयां बभूव चूर्णयां बभूविव चूर्णयां बभूविम असः अनुप्रयोगे चूर्णयामास चूर्णयामासतुः चूर्णयामासुः चूर्णयामासिथ चूर्णयामासथुः चूर्णयामास चूर्णयामास चूर्णयामासिव चूर्णयामासिम लुटि परस्मैपदपक्षे तत्र रूपाणि भवन्ति चूर्णयिता चूर्णयितारौ चूर्णयितारः चूर्णयितासि चूर्णयितास्थः चूर्णयितास्थ चूर्णयितास्मि चूर्णयितास्वः चूर्णयितास्मः आत्मनेपदपक्षे चूर्णयिता चूर्णयितारौ चूर्णयितारः चूर्णयितासे चूर्णयितासाथे चूर्णयिताध्वे चूर्णयिताहे चूर्णयितास्वहे चूर्णयितास्महे समीचीनं ततः अग्रे लृट् लकारस्य परस्मैपदपक्षे चूर्णयिष्यति चूर्णयिष्यतः चूर्णयिष्यन्ति चूर्णयिष्यसि चूर्णयिष्यथः चूर्णयिष्यथ चूर्णयिष्यामि चूर्णयिष्यावः चूर्णयिष्यामः आत्मनेपदपक्षे चूर्णयिष्यते चूर्णयिष्येते चूर्णयिष्यन्ते चूर्णयिष्यसे चूर्णयिष्येथे चूर्णयिष्यध्वे चूर्णयिष्ये चूर्णयिष्यावहे चूर्णयिष्यामहे तदनन्तरं आम् लोटि परस्मैपदपक्षे चूर्णयतु चूर्णयतात् चूर्णयतां चूर्णयन्तु चूर्णय चूर्णयतात् चूर्णयतं चूर्णयत चूर्णयानि चूर्णयाव चूर्णयाम आत्मनेपदपक्षे चूर्णयतां चूर्णयेतां चूर्णयन्तां चूर्णयस्व चूर्णयेथां चूर्णयध्वं चूर्णयै चूर्णयावहै चूर्णयामहै लङि परस्मैपदपक्षे अचूर्णयत् अचूर्णयताम् अचूर्णयन्त नैव अचूर्णयन् अचूर्णयः अचूर्णयतम् अचूर्णयत अचूर्णयम् अचूर्णयाव अचूर्णयाम आत्मनेपदपक्षे अचूर्णयत अचूर्णयेताम् अचूर्णयन्त अचूर्णयथाः अचूर्णयेथाम् अचूर्णयध्वम् अचूर्णये अचूर्णयावहि अचूर्णयामहि विधिलिङ्गि परस्मैपदपक्षे चूर्णयेत् चूर्णयेतां चूर्णयेयुः चूर्णयेः चूर्णयेतं चूर्णयेत चूर्णयेयं चूर्णयेव चूर्णयेम आत्मनेपदपक्षे चूर्णयेत चूर्णयेयातां चूर्णयेरन् चूर्णयेथाः चूर्णयेयाथां चूर्णयेध्वं चूर्णयेय चूर्णयेवहि चूर्णयेमहि ततः आशीर्लिङ्गि परस्मैपदपक्षे चूर्ण्यात् चूर्ण्यास्तां चूर्ण्यासुः चूर्ण्याः चूर्ण्यास्तं चूर्ण्यास्ता चूर्ण्यासं चूर्ण्यास्व चूर्ण्यास्म आत्मनेपदपक्षे चूर्णैषीष्ट चूर्णैषीयास्तां चूर्णैषीरन् चूर्णैषीष्ठाः चूर्णैषीयास्थां चूर्णैषीढ्वं चूर्णैषीय चूर्णैषीवहि चूर्णैषीमहि ततः लुङि परस्मैपदपक्षे अचुचूर्णत् अचुचूर्णताम् अचुचूर्णन् अचुचूर्णः अचुचूर्णतम् अचुचूर्णत अचुचूर्णम् अचुचूर्णाव अचुचूर्णाम आत्मनेपदपक्षे अचुचूर्णता अचुचूर्णेताम् अचुचूर्णन्त अचुचूर्णथाः अचुचूर्णेथाम् अचुचूर्णध्वम् अचुचूर्णे अचुचूर्णावहि अचुचूर्णामहि लृङ्लकारस्य परस्मैपदपक्षे अचूर्णयिष्यत् अचूर्णयिष्यताम् अचूर्णयिष्यन् अचूर्णयिष्यः अचूर्णयिष्यतम् अचूर्णयिष्यत अचूर्णयिष्यम् अचूर्णयिष्याव अचूर्णयिष्याम आत्मनेपदपक्षे अचूर्णयिष्यत अचूर्णयिष्येताम् अचूर्णयिष्यन्त अचूर्णयिष्यथाः अचूर्णयिष्येथाम् अचूर्णयिष्यध्वम् अचूर्णयिष्ये अचूर्णयिष्यावहि अचूर्णयिष्यामहि समीचीनं ततः अग्रिमः धातुः अधुना पठनीयः वर्तते प्रथप्रख्याने इति धातुः अधुना पठनीयः अस्ति
एवं किल। तत्र लुङि कश्चन विशेषः वक्ष्यते, ततः पूर्वम् एतद्धातोः रूपाणि कथयामः। तत्र प्रार्थयति इति एकं रूपं मूले प्रदत्तं वर्तते। व्याख्याता कथयति प्रार्थयति इति णिचि उपधावृद्धिरिति भावः इत्युक्तम्। अग्रे अस्तु रूपाणि वदामः, अदु कः सिद्धान्तः अस्ति तं पश्यामः। नन्वस्य घटादिकत्वेन, नाम घटादिषु वयं पठितः, मित्वात् ह्रस्वः स्यात्, मितां ह्रस्वः इति। अतः प्रार्थयति इति न स्यात्, प्रथयति इति स्यात् इति भावः। इत्यतः आह नान्ये इति मूले उक्तं खलु, किं नान्ये मितो अहेतौ इति वक्ष्यमाणत्वात्, मूले उक्तं खलु, इति वक्ष्यमाणत्वात् नास्य मित्वं, नाम एतद् वचनं वक्ष्यते, अग्रे वक्ष्यते, सद्यः नोक्तं वर्तते, अग्रे वक्ष्यते। नाम ज्ञपादयः ये पञ्चधातवः सन्ति, तेभ्यः भिन्नाः अथवा तेभ्यः इतरे ये धातवः सन्ति, तेषां धातूनां स्वार्थिके णिचि परतः मित्वं न भवति इति तस्य अर्थः वक्ष्यते, अत्रैव गणे वक्ष्यते। अतः अस्य मित्वं न भवति इति कथयति अग्रे व्याख्याता। ज्ञपादिपञ्चकव्यतिरिक्तचुरादिषु मित्वनिषेधादिति भावः। तदेव यः सरलीकृत्य मया अर्थः उक्तः एव, तदेव वदन्नस्ति। कथयति घटादिकस्य तु मित्वात् हेतुमण्णिचि प्रथयति इत्येव भवति। हेतुमण्णिचि तस्य तु प्रथयति इत्येव भविष्यति। न च चौरादिकस्य एव मित्वार्थं घटादौ अनुवादः किं न स्यादिति वाच्यं। नान्ये मितो अहेतौ इति निषेधात् इत्यलम्। अस्तु, तर्हि लुङि कश्चन विशेषः अग्रे वक्ष्यते। अतः लुङः पूर्वं यावन्ति रूपाणि सम्भवन्ति, यावत्सु लकारेषु तानि रूपाणि तु वयं वदामः। तर्हि लटि प्रार्थयति, प्रार्थयतः, प्रार्थयन्ति, प्रार्थयसि, प्रार्थयथः, प्रार्थयथ, प्रार्थयामि, प्रार्थयावः, प्रार्थयामः। आत्मनेपदपक्षे प्रार्थयते, प्रार्थयेते, प्रार्थयन्ते, प्रार्थयसे, प्रार्थयेथे, प्रार्थयित्वे, प्रार्थये, प्रार्थयावहे, प्रार्थयामहे। लिटि तत्र परस्मैपदपक्षे प्रार्थयाञ्चकार, प्रार्थयाञ्चकृतुः, प्रार्थयाञ्चक्रुः, प्रार्थयाञ्चकर्थ, प्रार्थयाञ्चकृतुः, प्रार्थयाञ्चक्र, प्रार्थयाञ्चकार, प्रार्थयाञ्चकर, प्रार्थयाञ्चकृव, प्रार्थयाञ्चकृम। भुवः अनुप्रयोगे प्रार्थयां बभूव, प्रार्थयां बभूवत्तुः, प्रार्थयां बभूवुः, प्रार्थयां बभूविथ, प्रार्थयां बभूवत्थुः, प्रार्थयां बभूव, प्रार्थयां बभूव, प्रार्थयां बभूविव, प्रार्थयां बभूविम। ततः लिटि नैव असः अनुप्रयोगे प्रार्थयामास, प्रार्थयामासतुः, प्रार्थयामासुः, प्रार्थयामासिथ, प्रार्थयामासत्थुः, प्रार्थयामास, प्रार्थयामास, प्रार्थयामासिव, प्रार्थयामासिम। लुटि परस्मैपदपक्षे प्रार्थयिता, प्रार्थयितारौ, प्रार्थयितार। नैव लिटि आत्मनेपदपक्षे अपि वक्तव्यं खलु। प्रार्थयाञ्चक्रे, प्रार्थयाञ्चक्राते, प्रार्थयाञ्चक्रिरे, प्रार्थयाञ्चकृषे, प्रार्थयाञ्चक्राथे, प्रार्थयाञ्चकृढ्वे, प्रार्थयाञ्चक्रे, प्रार्थयाञ्चकृवहे, प्रार्थयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे प्रार्थयितासि, नैव प्रार्थयिता, प्रार्थयितारौ, प्रार्थयितारः, प्रार्थयितासि, प्रार्थयितास्थः, प्रार्थयितास्थ, प्रार्थयितास्मि, प्रार्थयितास्वः, प्रार्थयितास्मः। ततः आत्मनेपदपक्षे प्रार्थयिता, प्रार्थयितारौ, प्रार्थयितारः, प्रार्थयितासे, प्रार्थयितासाथे, प्रार्थयिताद्वे, प्रार्थयिताहे, प्रार्थयितास्वहे, प्रार्थयितास्महे।
ततः लृट्लकारे परस्मैपदपक्षे प्रार्थयिष्यति प्रार्थयिष्यतः प्रार्थयिष्यन्ति प्रार्थयिष्यसि प्रार्थयिष्यथः प्रार्थयिष्यथ प्रार्थयिष्यामि प्रार्थयिष्यावः प्रार्थयिष्यामः आत्मनेपदपक्षे प्रार्थयिष्यते प्रार्थयिष्येते प्रार्थयिष्यन्ते प्रार्थयिष्यसे प्रार्थयिष्येथे प्रार्थयिष्यध्वे प्रार्थयिष्ये प्रार्थयिष्यावहे प्रार्थयिष्यामहे लोटि परस्मैपदपक्षे प्रार्थयतु प्रार्थयतात् प्रार्थयतां प्रार्थयन्तु प्रार्थय प्रार्थयतात् प्रार्थयतं प्रार्थयत प्रार्थयानि प्रार्थयाव प्रार्थयाम आत्मनेपदपक्षे प्रार्थयतां प्रार्थयेतां प्रार्थयन्तां प्रार्थयस्व प्रार्थयेथां प्रार्थयध्वं प्रार्थयै प्रार्थयावहै प्रार्थयामहै लङि परस्मैपदपक्षे अप्रार्थयत् अप्रार्थयताम् अप्रार्थयन् अप्रार्थयः अप्रार्थयतम् अप्रार्थयत अप्रार्थयम् अप्रार्थयाव अप्रार्थयाम आत्मनेपदपक्षे अप्रार्थयत अप्रार्थयेताम् अप्रार्थयन्त अप्रार्थयतः अप्रार्थयेथाम् अप्रार्थयध्वम् अप्रार्थये अप्रार्थयावहि अप्रार्थयामहि विधिलिङ्गि परस्मैपदपक्षे प्रार्थयेत् प्रार्थयेतां प्रार्थयेयुः प्रार्थयेः प्रार्थयेतं प्रार्थयेत प्रार्थयेयं प्रार्थयेव प्रार्थयेम आत्मनेपदपक्षे प्रार्थयेत प्रार्थयेयातां प्रार्थयेरन् प्रार्थयेथाः प्रार्थयेयाथां प्रार्थयेध्वं प्रार्थयेय प्रार्थयेवहि प्रार्थयेमहि ततः आशीर्लिङ्गि परस्मैपदपक्षे प्रार्थ्यात् प्रार्थ्यास्तां प्रार्थ्यासुः प्रार्थ्याः प्रार्थ्यास्तं प्रार्थ्यास्ता प्रार्थ्यासं प्रार्थ्यास्व प्रार्थ्यास्म लुङि प्रार्थयिषीष्ट प्रार्थयिषीयास्तां प्रार्थयिषीरन् प्रार्थयिषीष्ठाः प्रार्थयिषीयास्थां प्रार्थयिषीध्वं प्रार्थयिषीय प्रार्थयिषीवहि प्रार्थयिषीमहि इति इमानि रूपाणि भवन्ति ततः लुङ्लकारः अग्रे अस्ति तत्र कश्चन विषयः उच्यमानः वर्तते व्याख्याता इङ्गितं करोति अतस्मृ मूले सूत्रं पश्यामश्चेत् अतस्मृदृत्वरप्रथमरदस्तृस्पशाम् इति सूत्रम् अस्ति सूत्रे प्रथमं पदं भवति अत् इति प्रथमान्तं भवति स्मृदृत्वरप्रथमरदस्तृस्पशाम् इति षष्ठ्यन्तं षष्ठीविभक्तेः बहुवचनान्तं भवति अत्र स्मृ च दृ च त्वरश्च प्रथश्च मृदश्च stru च स्पश च स्मृदृ त्वर प्रथम रद स्त्रुस्पशः तेषां स्मृदृ त्वर प्रथम रदस्त्रुस्पशाम् एवम् इतरेतरयोगद्वन्द्वः भवति साप्तमिकमिदं सूत्रम् व्याख्याता कथयति अभ्यासस्येति अग्रे कथयति अत्र लोपोऽभ्यासस्य इत्यतस्तदनुवृत्तेरिति भावः चङ्परेणौ इति सन्वल्लघुनि चङ्परेण ग्लोपे इत्यतः चङ्परे इत्यतः इत्यनुवर्तते चङ्परः यस्मात् इति बहुव्रीहिः अन्यपदार्थस्त्वर्थात् णिरेव भवति इत्वेति सन्नितः इति इत्वस्य अपवादः इत्यर्थः सूत्रार्थः द्रष्टव्यः मूले येषाम् अभ्यासस्य येषां नाम एते ये अत्र धातवः पठिताः वर्तन्ते तेषां येषाम् अभ्यासस्य अकारः अन्तादेशः स्यात् चङ्परेणम् एवं खलु अभ्यासस्य अकारः अन्तादेशः भवति कदा चङ्परेणम् इति उच्यते एवं खलु अतः अयं कश्चन विशेषः अपप्रथत् इत्वापवादः इत्युक्तम् वा न वा तर्हि अभ्यासस्य अयं किमुच्यते येषाम् अभ्यासस्य अकारः अन्तादेशः स्यात् चङ्परेणौ एवमेव सन्नितः इति इत्वस्य अपवादः सम्यक् मूले उक्तमेव खलु अन्यथा
अपि पृथत् इति किमपि अनिष्टं रूपं भवति स्म इति भावः। अतः एतेषां धातूनां सन्दर्भे इदम् अत्वं विशेषेण स्मर्तव्यं। व्याख्याता अग्रे कथयति अत्र अत्वविधानादेव सन्वत्वविधौ अनेक हल् व्यवधानेऽपि लघुवर्गत्वम् इति विज्ञायते। अन्यथा येन नाव्यवधानन्यायात् एकहल् व्यवधानस्य एव आश्रयणात् अत्र सन्वत्वविरहादेव इत्व अप्रवृत्त्या किन्तेन संयोगे परे गुरुत्वान् नाभ्यासदीर्घः इत्यपि अस्ति विशेषः। अस्तु तर्हि लङि आम् एकं रूपं तु मूले दत्तमेव अस्ति अपप्रथत् एवं खलु अपप्रथत् अपप्रथताम् अपप्रथन् अपप्रथः अपप्रथत् अपप्रथतम् अपप्रथत अपप्रथम् अपप्रथाव अपप्रथाम लुङि अपप्रथता अपप्रथेताम् अपप्रथन्त अपप्रथथाः अपप्रथेथाम् अपप्रथध्वम् अपप्रथे अपप्रथावहि अपप्रथामहि इति आत्मनेपदपक्षे। लृङि परस्मैपदपक्षे अप्राथयिष्यत् अप्राथयिष्यताम् अप्राथयिष्यन् अप्राथयिष्यः अप्राथयिष्यतम् अप्राथयिष्यत अप्राथयिष्यम् अप्राथयिष्याव अप्राथयिष्याम। आत्मनेपदपक्षे अप्राथयिष्यत अप्राथयिष्येताम् अप्राथयिष्यन्त अप्राथयिष्यथाः अप्राथयिष्येथाम् अप्राथयिष्यध्वम् अप्राथयिष्ये अप्राथयिष्यावहि अप्राथयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रिमः धातुः अधुना द्रष्टव्यः वर्तते। सः च भवति एवं पृथु प्रक्षेपे प्रक्षेपार्थे अयं धातुः भवति। व्याख्याता कथयति ऋदुपदः अयं ऋदुपदः वर्तते इति अर्थः। पर्थयति इति कथयति णिचि लघुपदगुणः रपरत्वम् इति एवं खलु। अग्रे लुङि विशेषः वक्ष्यते उर्रुत् इत्यनेन। ततः पूर्वं यानि रूपाणि अत्र भवन्ति तानि सर्वाणि अपि कथयामः। पर्थयति पर्थयतः पर्थयन्ति सकर्मकः च भवति अयं धातुः इत्यपि स्मर्तव्यं। पर्थयसि पर्थयथः पर्थयथ पर्थयामि पर्थयावः पर्थयामः। ततः लटि आत्मनेपदे पर्थयते पर्थयेते पर्थयन्ते पर्थयसे पर्थयेथे पर्थयध्वे पर्थये पर्थयावहे पर्थयामहे। लिटि परस्मैपदपक्षे पर्थयाञ्चकार पर्थयाञ्चक्रतुः पर्थयाञ्चक्रुः पर्थयाञ्चकर्थ पर्थयाञ्चकृत्थुः पर्थयाञ्चक्र पर्थयाञ्चकार पर्थयाञ्चकृव पर्थयाञ्चकृम। भुवः अनुप्रयोगे पर्थयां बभूव पर्थयां बभूवत्तुः पर्थयां बभूवुः पर्थयां बभूविथ पर्थयां बभूवथुः पर्थयां बभूव पर्थयां बभूव पर्थयां बभूविव पर्थयां बभूविम। ततः असः अनुप्रयोगे पर्थयामास पर्थयामासतुः पर्थयामासुः पर्थयामासिथ पर्थयामासथुः पर्थयामास पर्थयामास पर्थयामासिव पर्थयामासिम। तदनन्तरम् आत्मनेपदपक्षे पर्थयाञ्चक्रे पर्थयाञ्चक्राते पर्थयाञ्चक्रिरे पर्थयाञ्चकृषे पर्थयाञ्चक्राथे पर्थयाञ्चकृढ्वे पर्थयाञ्चक्रे पर्थयाञ्चकृवहे पर्थयाञ्चकृमहे इति इमानि रूपाणि भवन्ति लिटि। ततः अग्रे लुट् लकारः भवति। तस्य परस्मैपदपक्षे आम् पर्थयिता पर्थयितारौ पर्थयितारः पर्थयितासि पर्थयितास्थः पर्थयितास्था पर्थयितास्मि पर्थयितास्वः पर्थयितास्मः। आत्मनेपदपक्षे पर्थयिता पर्थयितारौ पर्थयितारः पर्थयितासे पर्थयितासाथे पर्थयिताध्वे पर्थयिताहे पर्थयितास्वहे पर्थयितास्महे। तदनन्तरं लृटि परस्मैपदपक्षे पर्थयिष्यति पर्थयिष्यतः पर्थयिष्यन्ति पर्थयिष्यसि पर्थयिष्यत्थः पर्थयिष्यथ पर्थयिष्यामि पर्थयिष्यावः पर्थयिष्यामः। आत्मनेपदपक्षे पर्थयिष्यते पर्थयिष्येते पर्थयिष्यन्ते पर्थयिष्यसे पर्थयिष्येथे पर्थयिष्यध्वे
प्रार्थयिष्ये, प्रार्थयिष्यावहे, प्रार्थयिष्यामहे। ततः लोटि परस्मैपदपक्षे प्रार्थयतु प्रार्थयतु प्रार्थयतात् प्रार्थयतां प्रार्थयन्तु प्रार्थय प्रार्थयतात् प्रार्थयतं प्रार्थयत प्रार्थयं प्रार्थयानि प्रार्थयाव प्रार्थयाम। आत्मनेपदपक्षे प्रार्थयतां प्रार्थयेतां प्रार्थयन्तां प्रार्थयस्व प्रार्थयेतां प्रार्थयध्वं प्रार्थयै प्रार्थयावहै प्रार्थयामहै। लङि परस्मैपदपक्षे अपार्थयत् अपार्थयेताम् अपार्थयन् अपार्थयः अपार्थयेताम् अपार्थयध्वम् अपार्थये अपार्थयावहि अपार्थयामहि। आत्मनेपदपक्षे अपार्थयत अपार्थयेताम् अपार्थयन्त अपार्थयथाः अपार्थयेताम् अपार्थयध्वम् अपार्थये अपार्थयावहि अपार्थयामहि। द्विलिङ्गि परस्मैपदपक्षे प्रार्थयेत प्रार्थयेतां प्रार्थयेयुः प्रार्थयेः प्रार्थयेतं प्रार्थयेत प्रार्थयेयं प्रार्थयेव प्रार्थयेम। आत्मनेपदपक्षे प्रार्थयेत प्रार्थयेयातां प्रार्थयेरन् प्रार्थयेथाः प्रार्थयेयाथां प्रार्थयेध्वं प्रार्थयेय प्रार्थयेवहि प्रार्थयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे प्रार्थ्यात् प्रार्थ्यास्तां प्रार्थ्यासुः प्रार्थ्याः प्रार्थ्यास्तं प्रार्थ्यास्ता प्रार्थ्यासं प्रार्थ्यास्व प्रार्थ्यास्म। आत्मनेपदपक्षे प्रार्थयिषीष्ट प्रार्थयिषीयास्तां प्रार्थयिषीरन् प्रार्थयिषीष्ठाः प्रार्थयिषीयास्तां प्रार्थयिषीढ्वं प्रार्थयिषीय प्रार्थयिषीवहि प्रार्थयिषीमहि इति इमानि रूपाणि भवन्ति। ततः अग्रे लुङ् लकारः अस्ति। लुङि कश्चन विशेषः उच्यमानः वर्तते। सूत्रं वर्तते अग्रे उर्वृत् इति। सूत्रे द्वे पदे भवतः प्रथमं पदम् उहु इति षष्ठ्यन्तं पदं भवति ऋ इति शब्दस्य। ऋत् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। व्याख्याता कथयति ऋ इत्यस्य उः इति षष्ठ्यन्तं रूपं णौचङ्ग्यबधायाः ह्रस्वः इत्यतः नौचङ्ग्योपधायाः इत्यनुवर्तते। जिघ्रतेर्वा इत्यतः वा इत्यनुवर्तते। तदाह उपधाया इति सूत्रार्थः मूले द्रष्टव्यः। उपधायाः ऋवर्णस्य स्थाने ऋत् स्यात् वा चङ्परेणौ इदं ऋत्वं भवति। एवं खलु अग्रे उच्यते। व्याख्याता कथयति ननु ऋकारस्य ऋकारविधिर्व्यर्थः इत्यत आह। एवं खलु उपधायाः ऋवर्णस्य स्थाने ऋत् स्यात्। नाम ऋवर्णस्य ऋकारविधानमेव प्रकृते तु क्रियमाणं वर्तते किल इत्यत आह। इररारामपवादः मूले उक्तं खलु इररारामपवादः कोऽर्थः यत् अयं तत्र इर् अर् आर् एतेषाम् अपवादः वर्तते। स च इर् स च अर् सः च आर् कथं प्राप्तः भवति तद् व्याख्याता कथयन्नस्ति। कथयति कृतसंशब्दने अचीकृतत् इत्यादौ उपधायाश्च इति इत्वे रपरत्वे इर् प्राप्तः। अमीं मृजत् इत्यत्र तु मृजेर्वृद्धिः इति आर् प्राप्तः। प्रकृतपृथधातौ तु चङि परे प्रत्ययलक्षणेन निजमाश्रित्य लघुपदगुणे रपरत्वे अर् प्राप्तः तेषाम् अपवादः इत्यर्थः। इर्च अर्च आर्च इररारः तेषाम् इरराम् इति भावः। इर्च अर्च आर्च इररारः तेषाम् इरराराम् अपवादः इति भावः। अस्तु इति कश्चन विशेषः। तर्हि प्रकृते लघुपदगुणत्वे रपरत्वे अर् प्राप्तः सः न अत्र भवति इति भावः। अतः अपि पृथत्
विकल्पेन खलु इदं कार्यमुक्तम्। अतः पक्षे अपप्रथत् अपपर्थत् नाम अरिति भविष्यत्येव इति भावः। अस्तु, एवं तर्हि ऋत्वपक्षे रूपाणि आदौ कथयामः। व्याख्याता किं कथयन् अस्ति? अपिप्रथत् इत्यत्र कथयति णिचमाश्रित्य प्राप्तं गुणं बाधित्वा ऋकारे द्वित्वे इरदत्वे हरादिशेषे सन्वत्वादित्वे दीर्घे रूपमिति भावः। एवं खलु। अतः अपि पृथत्, अपि पृथताम्, अपि पृथन्, अपि पृथः, अपि पृथतम्, अपि पृथत, अपि पृथम्, अपि पृथाव, अपि पृथाम। इदानीं गुणः पक्षे अपपर्थत्, अपपर्थताम्, अपपर्थन्, अपपर्थः, अपपर्थतम्, अपपर्थत, अपपर्थम्, अपपर्थाव, अपपर्थाम। ततः आम् आत्मनेपदपक्षे अपि पृथता, अपि पृथताम्, अपि पृथन्त, अपि पृथथाः, अपि नैव अपि पृथथाः, अपि पृथथाम्, अपि पृथता, अपि पृथं नैव अपि पृथे, अपि पृथा सत्यं अपि पृथे, अपि पृथे, अपि पृथाव नैव अपि पृथे, अपि पृथावहि, अपि पृथामहि। अरः पक्षे अपि पर्थता, अपि पर्थेताम्, अपि पर्थन्त, अपि पर्थथाः, अपि पर्थेताम्, अपि पर्थध्वम्, अपि पर्थे, अपि पर्थावहि, अपि पर्थामहि इति च पक्षे रूपाणि भविष्यन्ति। लृङ्लकारे तत्रापि परस्मैपदपक्षे अपर्थयिष्यत्, अपर्थयिष्यताम्, अपर्थयिष्यन्, अपर्थयिष्यः, अपर्थयिष्यतम्, अपर्थयिष्यत, अपर्थयिष्यम्, अपर्थयिष्याव, अपर्थयिष्याम। आत्मनेपदपक्षे अपर्थयिष्यत, अपर्थयिष्येताम्, अपर्थयिष्यन्त, अपर्थयिष्यथाः, अपर्थयिष्येथाम्, अपर्थयिष्यध्वम्, अपर्थयिष्ये, अपर्थयिष्यावहि, अपर्थयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे किमुच्यते इति चेत् पथ इत्येके व्याख्याता किं कथयन्नस्ति? अपपर्थदिति ऋत्वाभावपक्षे द्विर्वचने अचीति निषेधात् गुणात् प्राग्द्वित्वे उरदत्वे हलादिशेषे ऋकारस्य णिचमाश्रित्य गुणेरपरत्वे अपपर्थदित्यत्र लघुपरकत्वाभावेन सन्वत्वविरहात् इत्वदीर्घौ नेति भावः। अस्तु, अग्रे कथयति पथ इत्येके नाम पर्थ इति तु पठ्यते एव, नैव पृथ इति प्रक्षेपार्थः पठ्यते एव, परन्तु पथ इति अपि अत्र प्रक्षेपार्थे कैश्चित् धातुः एषः पठ्यते इति भावः। तस्य एकं रूपं मूले प्रदत्तं दृश्यते पाथयति इति। अन्यानि रूपाणि वयं कथयामः। आम्, तत्र लिटि पाथयति, पाथयतः, पाथयन्ति, पाथयसि, पाथयत्थः, पाथयथ, पाथयामि, पाथयावः, पाथयामः। आत्मनेपदपक्षे पाथयते, पाथयेते, पाथयन्ते, पाथयसि, पाथयेथे, पाथयध्वे, पाथये, पाथयावहे, पाथयामहे। ततः लिटि परस्मैपदपक्षे पाथयान् चकार, पाथयान् चक्रतुः, पाथयान् चक्रुः, पाथयान् चकर्थ, पाथयान् चक्रथुः, पाथयान् चक्र, पाथयान् चकार, पाथयान् चकर, पाथयान् चक्रुव, पाथयान् चक्रुम। भुवः अनुप्रयोगे पाथयां बभूव, पाथयां बभूवतुः, पाथयां बभूवुः। मध्यमपुरुषे पाथयां बभूव, पाथयां बभूविव, पाथयां नैव पाथयां बभूविथ, पाथयां बभूवथुः, पाथयां बभूव, पाथयां बभूव, पाथयां बभूविव, पाथयां बभूविम। असः अनुप्रयोगे पाथयामास, पाथयामासतुः, पाथयामासुः, पाथयामासिथ, पाथयामासथुः, पाथयामास, पाथयामास, पाथयामासिव, पाथयामासिम। ततः आत्मनेपदपक्षे पाथयान्
चक्रे पाथयान् चक्राते पाथयान् चक्रिरे पाथयान् चक्रुषे पाथयान् चक्राथे पाथयान् चक्रुड्ढे पाथयान् चक्रे पाथयान् चक्रुवहे पाथयान् चक्रुमहे इति इमानि रूपाणि भवन्ति। ततः लुटि परस्मैपदपक्षे पाथयिता पाथयितारो पाथयितारः पाथयितासि पाथयितास्थः पाथयितास्था पाथयितास्मि पाथयितास्वः पाथयितास्मः। आत्मनेपदपक्षे पाथयिता पाथयितारो पाथयितारः पाथयितासे पाथयितासाथे पाथयिताध्वे पाहितास्वहे पाहिताहे पाहितास्वहे क्षन्तव्य पाथयिताहे पाथयितास्वहे पाथयितास्महे थकारः अपि वक्तव्यः खलु। अस्तु लृटि परस्मैपदपक्षे पाथयिष्यति पाथयिष्यतः पाथयिष्यन्ति पाथयिष्यसि पाथयिष्यत्थः पाथयिष्यथ पाथयिष्यामि पाथयिष्यावः पाथयिष्यामः। आत्मनेपदपक्षे पाथयिष्यते पाथयिष्येते पाथयिष्यन्ते पाथयिष्यसे पाथयिष्येथे पाथयिष्यध्वे पाथयिष्ये पाथयिष्यावहे पाथयिष्यामहे। लोटी परस्मैपदपक्षे पाथयतु पाथयतात् पाथयतां पाथयन्तु पाथय पाथयतात् पाथयतं पाथयत पाथयानि पाथयाव पाथयाम। आत्मनेपदपक्षे पाथयतां पाथयेतां पाथयन्तां पाथयस्व पाथयेथां पाथयध्वं पाथयै पाथयावहै पाथयामहै। लङि परस्मैपदपक्षे अपाथयत् अपाथयताम् अपाथयन् अपाथयः अपाथयतम् अपाथयत अपाथयम् अपाथयाव अपाथयाम। आत्मनेपदपक्षे अपाथयत अपाथयेताम् अपाथयन्त अपाथयत्थाः अपाथयेथाम् अपाथयध्वम् अपाथये अपाथयावहि अपाथयामहि। विधिलिङ्गि परस्मैपदपक्षे पाथयेत् पाथयेयातां पाथयेयुः पाथयेः पाथयेयात् पाथयेः पाथयेयाथां पाथयेत पाथयेय पाथयेवहि पाथयेमहि एवं खलु इति आत्मनेपदपक्षे। आशीर्लिङ्गि परस्मैपदपक्षे पाथ्यात् पाथ्यास्तां पाथ्यासुः पाथ्याः पाथ्यास्तं पाथ्यास्ता पाथ्यासं पाथ्यास्व पाथ्यास्म। आत्मनेपदपक्षे पाथयिषीष्ट पाथयिषीयास्तां पाथयिषीरन् पाथयिषीष्ठाः पाथयिषीयास्थां पाथयिषीढ्वं पाथयिषीय पाथयिषीवहि पाथयिषीमहि। लुङि परस्मैपदपक्षे अपि पथत् अपि पथताम् अपि पथन् अपि पथः अपि पथतम् अपि पथत अपि पथम् अपि पथाव अपि पथाम। आत्मनेपदपक्षे अपि पथता अपि पथेताम् अपि पथन्त अपि पथथाः अपि पथेथाम् अपि पथध्वम् अपि पथे अपि पथावहि अपि पथामहि। लृङि परस्मैपदपक्षे अपाथयिष्यत् अपाथयिष्यन् अपाथयिष्यत् अपाथयिष्यताम् अपाथयिष्यन् अपाथयिष्यः अपाथयिष्यतम् अपाथयिष्यत अपाथयिष्यम् अपाथयिष्याव अपाथयिष्याम। लृङि अपाथयिष्यत् अपाथयिष्यत अपाथयिष्येताम् अपाथयिष्यन्त अपाथयिष्यथाः अपाथयिष्येथाम् अपाथयिष्यध्वम् अपाथयिष्ये अपाथयिष्यावहे पाथयिष्यामहे इति एतावान् विशेषः कश्चन एतद्धातुगतः भवति। अग्रे धातुः भवति शम्बसम्बन्धे इति। एषः शादिः भवति शोपदेशः धातुः भवति। अतः धात्वादेः शस्सः इत्यनेन षकारस्य सकारः भवति। व्याख्यात्रारूपद्वयमत्र प्रदत्तं वर्तते। सम्बयति इति लटः क्षन्तव्यः व्याख्यात्राणां मूले सम्बयति इति लटः अससम्बत् इति च लुङः रूपं प्रदत्तं वर्तते। अस्तु सर्वाणि रूपाणि वयं वदिष्यामः। आम् तत्र लटि परस्मैपदपक्षे
संबयति इति। संबयति संबयतः संबयन्ति संबयसि संबयथः संबयथा संबयामि संबयावः संबयामः। आत्मनेपदपक्षे संबयते संबयेते संबयन्ते संबयसे संबयेथे संबयध्वे संबये संबयावहे संबयामहे। एवं खलु। लिटि परस्मैपदपक्षे संबयान् चकार संबयान् चक्रतुः संबयान् चक्रुः संबयान् चकर्थ संबयान् चक्रतुः संबयान् चक्र संबयान् चकार संबयान् चक्र संबयान् चक्रुः संबयान् चक्रुम। भुवः अनुप्रयोग संबयां बभूव संबयां बभूवतुः संबयां बभूवुः संबयां बभूविथ संबयां बभूवथुः संबयां बभूव संबयां बभूव संबयां बभूविव संबयां बभूविम। असः अनुप्रयोगे संबयामास संबयामासतुः संबयामासुः संबयामासिथ संबयामास संबयामासिथ संबयामासथुः संबयामास संबयामास संबयामासिव संबयामासिम। लुटि नैव आत्मनेपदे लृटि संबयान् चक्रे संबयान् चक्राते संबयान् चक्रिरे संबयान् चक्रुषे संबयान् चक्राथे संबयान् चक्रुड्वे संबयान् चक्रे संबयान् चक्रुवहे संबयान् चक्रुमहे। लुटि परस्मैपदपक्षे संबयिता संबयितारौ संबयितारः संबयितासि संबयितास्थः संबयितास्थ संबयितास्मि संबयितास्वः संबयितास्मः। आत्मनेपदपक्षे संबयिता संबयिता संबयितारौ संबयितारः संबयितासे संबयितासाथे संबयिताध्वे संबयिताहे संबयितास्वहे संबयितास्महे। एवं खलु। शम्ब सम्बन्धनार्थे अस्ति, सकर्मक एव। ततः लृटि परस्मैपदपक्षे संबयिष्यति संबयिष्यतः संबयिष्यन्ति संबयिष्यसि संबयिष्यथः संबयिष्यथ संबयिष्यामि संबयिष्यावः संबयिष्यामः। आत्मनेपदपक्षे संबयिष्यते संबयिष्येते संबयिष्यन्ते संबयिष्यसे संबयिष्येथे संबयिष्यध्वे संबयिष्ये संबयिष्यावहे संबयिष्यामहे। लोटि परस्मैपदपक्षे संबयतु संबयतात् संबयतां संबयन्तु संबय संबयतात् संबयतं संबयत संबयानि संबयाव संबयाम। आत्मनेपदपक्षे संबयतां संबयेतां संबयन्तां संबयस्व संबयेथां संबयध्वं संबयै संबयावहै संबयामहै। लङि परस्मैपदपक्षे असंबयत् असंबयताम् असंबयन् असंबयः असंबयतम् असंबयत असंबयम् असंबयाव असंबयाम। आत्मनेपदपक्षे असंबयता असंबयेताम् असंबयन्त असंबयथाः असंबयेथाम् असंबयध्वम् असंबये असंबयावहि असंबयामहि। विधिलिङि परस्मैपदपक्षे संबयेत् संबयेतां संबयेयुः संबयेः संबयेतं संबयेत संबयेयं संबयेव संबयेम। आत्मनेपदपक्षे संबयेत संबयेयातां संबये नैव संबयेत् आमां संबयेत संबयेयातां संबयेरन् संबयेथाः संबयेयाथां संबयेध्वं संबयेय संबयेवहि संबयेमहि। आशीलिङि परस्मैपदपक्षे संब्यात् संब्यास्तां संब्यासुः संब्याः संब्यास्तं संब्यास्त संब्यासं संब्यास्व संब्यास्म। आत्मनेपदपक्षे संबयिषीष्ट संबयिषीयास्तां संबयिषीरन् संबयिषीष्ठाः संबयिषीयास्थां संबयिषीष्ठं संबयिषीय संबयिषीवहि संबयिषीमहि। विधिलिङि परस्मैपदपक्षे नैव अधुना लुङ्लकारः अस्ति। अससम्बत् मूले दत्तमस्ति खलु। अससम्बत् अससम्बताम् अससम्बन् अससम्बः अससम्बतम् अससम्बत अससम्बम् अससम्बाव अससम्बाम। आत्मनेपदपक्षे अससम्बत अससम्बेताम् अससम्बन्ता अससम्बथाः अससम्बेथाम् अससम्बद्धम् अससम्बे अससम्बावहि अससम्बामहि। एवं खलु। लृङ्लकारे परस्मैपदपक्षे असंबयिष्यत् असंबयिष्यताम् असंबयिष्यन् असंबयिष्यः असंबयिष्यतम् असंबयिष्यत असंबयिष्यम् असंबयिष्याव असंबयिष्याम। आत्मनेपदपक्षे असंबयिष्यत असंबयिष्येताम् असंबयिष्यन्त असंबयिष्यथाः असंबयिष्येथाम् असंबयिष्यध्वम् असंबयिष्ये असंबयिष्यावहे असंबयिष्यामहे। अग्रे कथयति मूले शम्बच अयं
नाम सम्बन्धनार्थे शम्ब इति अपि धातुः वर्तते, तस्य एकं क्रियापदं मूले प्रदत्तं वर्तते अशशम्बत्, अतः रूपाणि वदामः लटि। शम्बयति शम्बयतः शम्बयन्ति शम्बयसि शम्बयथः शम्बयथः शम्बयामि शम्बयावः शम्बयामः। आत्मनेपदपक्षे शम्बयते शम्बयेते शम्बयन्ते शम्बयसे शम्बयेथे शम्बयद्भे शम्बये शम्बयावहि शम्बयावहे शम्बयामहे। लिटि परस्मैपदपक्षे शम्बयाञ्चकार शम्बयाञ्चक्रतुः शम्बयाञ्चक्रुः शम्बयाञ्चकर्थ शम्बयाञ्चक्रथुः शम्बयाञ्चक्र शम्बयाञ्चकार शम्बयाञ्चकर शम्बयाञ्चकृभ शम्बयाञ्चकृम। आत्मनेपदपक्षे शम्बयाञ्चक्रे शम्बयाञ्चक्राते शम्बयाञ्चक्रिरे शम्बयाञ्चक्रुषे शम्बयाञ्चक्राथे शम्बयाञ्चक्राथे शम्बयाञ्चकृड्भे शम्बयाञ्चक्रे शम्बयाञ्चकृभे शम्बयाञ्चकृमहे। लिटि परस्मैपदपक्षे शम्बयां बभूव शम्बयां बभूवतुः शम्बयां बभूवुः शम्बयां बभूविथ शम्बयां बभूवथुः शम्बयां बभूव शम्बयां बभूव शम्बयां बभूविव शम्बयां बभूविम। असः अनुप्रयोगे शम्बयामास शम्बयामासतुः शम्बयामासुः शम्बयामासिथ शम्बयामासथुः शम्बयामास शम्बयामास शम्बयामासिव शम्बयामासिम। लुटि परस्मैपदपक्षे नैव लिटि एव आत्मनेपदपक्षे शम्बयाञ्चक्रे शम्बयाञ्चक्राते शम्बयाञ्चक्रिरे शम्बयाञ्चक्रुषे शम्बयाञ्चक्राथे शम्बयाञ्चकृड्भे शम्बयाञ्चक्रे शम्बयाञ्चकृभे शम्बयाञ्चकृमहे। ततः अग्रे लुटि परस्मैपदपक्षे शम्बयिता शम्बयितारौ शम्बयितारः शम्बयितासि शम्बयितास्थः शम्बयितास्थः शम्बयितास्थ शम्बयितास्मि शम्बयितास्वः शम्बयितास्मः। आत्मनेपदपक्षे शम्बयिता शम्बयितारौ शम्बयितारः शम्बयितासे शम्बयितासाथे शम्बयिताद्वै शम्बयिताहि शम्बयितास्वहे शम्बयितास्महे। लृटि परस्मैपदपक्षे शम्बयिष्यति शम्बयिष्यतः शम्बयिष्यन्ति शम्बयिष्यसि शम्बयिष्यथः शम्बयिष्यथ शम्बयिष्यामि शम्बयिष्यावः शम्बयिष्यामः। आत्मनेपदपक्षे शम्बयिष्यते शम्बयिष्येते शम्बयिष्यन्ते शम्बयिष्यसे शम्बयिष्येथे शम्बयिष्यद्भे शम्बयिष्ये शम्बयिष्यावहे शम्बयिष्यामहे। लोटि परस्मैपदपक्षे शम्बयतु शम्बयतात् शम्बयतां शम्बयन्तु शम्बय शम्बयतात् शम्बयतं शम्बयत शम्बयानि शम्बयाव शम्बयाम। आत्मनेपदपक्षे शम्बयतां शम्बयेतां शम्बयन्तां शम्बयस्व शम्बयेथां शम्बयध्वं शम्बये शम्बयावहि शम्बयामहि। एवं खलु। ततः लङि परस्मैपदपक्षे नैव लोटि आत्मनेपदे उत्तमपुरुषे शम्बयै शम्बयावहै शम्बयामहि। अस्तु। लङि परस्मैपदपक्षे अशम्बयत् अशम्बयताम् अशम्बयन् अशम्बयः अशम्बयदम् अशम्बयत अशम्बयम् अशम्बयाव अशम्बयाम। आत्मनेपदपक्षे अशम्बयत् अशम्बयता अशम्बयेताम् अशम्बयन्ताम् अशम्बयस्व अशम्बयेथाम् अशम्बयध्वम् अशम्बयै अशम्बयावहै अशम्बयामहि। विधिनि परस्मैपदपक्षे शम्बयेत शम्बयेतां शम्बयेयुः शम्बयेः शम्बयेतं शम्बयेत शम्बयेयं शम्बयेव शम्बयेम। आत्मनेपदपक्षे शम्बयेत शम्बयेयातां शम्बयेरन् शम्बयेथाः शम्बयेयाथां शम्बयेध्वं शम्बयेय शम्बयेवहि शम्बयेमहि। आशीलिङि परस्मैपदपक्षे शम्ब्यात् शम्ब्यास्तं शम्ब्यासुः शम्ब्याः शम्ब्यास्तं शम्ब्यास्थ शम्ब्यासं शम्ब्यास्व शम्ब्यास्म। आत्मनेपदपक्षे शम्बयिषीष्ट शम्बयिषीयास्तां शम्बयिषीरन् शम्बयिषीष्ठाः शम्बयिषीयास्थां शम्बयिषीठ्वं शम्बयिषीय शम्बयिषीवहि शम्बयिषीमहि। लुङि परस्मैपदपक्षे अशशम्बत् अशशम्बताम् अशशम्बन् अशशम्बः अशशम्बतम् अशशम्बत अशशम्बम् अशशम्बाव अशशम्बाम। आत्मनेपदपक्षे अशशम्बत अशशम्बेताम् अशशम्बन्त अशशम्बथाः अशशम्बेथाम् अशशम्बद्धम् अशशम्बे अशशम्बावहि अशशम्बामहि। लृङि परस्मैपदपक्षे अशम्बयिष्यत् अशम्बयिष्येताम् अशम्बयिष्यन्त अशम्बयिष्यः अशम्बयिष्येथाम् अशम्बयिष्यध्वम् अशम्बयिष्ये अशम्बयिष्यावहि अशम्बयिष्यामहि।
पुनः वदामि परस्मैपदपक्षे अशम्बयिष्यत् अशम्बयिष्यताम् अशम्बयिष्यन् अशम्बयिष्यः अशम्बयिष्यतम् अशम्बयिष्यत अशम्बयिष्यम् अशम्बयिष्याव अशम्बयिष्याम। ततः आत्मनेपदपक्षे अशम्बयिष्यत अशम्बयिष्येताम् अशम्बयिष्यन्त अशम्बयिष्यथाः अशम्बयिष्येथाम् अशम्बयिष्यध्वम् अशम्बयिष्ये अशम्बयिष्यावहि अशम्बयिष्यामहि इति एवं रीत्या रूपाणि भवन्ति। अग्रे मूले उच्यते साम्ब इत्येके। नाम अत्र साम्ब इति धातुः अस्ति इति केचन कथयन्ति। कस्मिन् अर्थे? सम्बन्धनार्थे। आम्, तर्हि तत्र आम्, तत्र रूपाणि भवेयुः। साम्बी इति धातुः स्यात् खलु, तस्य लटि परस्मैपदपक्षे साम्ब इति साम्बयतः साम्बयन्ति साम्बयसि साम्बयत्थः साम्बयथ साम्बयामि साम्बयावः साम्बयामः। आत्मनेपदपक्षे साम्बयते साम्बयेते साम्बयन्ते साम्बयसे साम्बयेथे साम्बयध्वे साम्बये साम्बयावहे साम्बयामहे। समीचीनं। ततः लिट्लकारः भवति परस्मैपदपक्षे साम्बयान् चकार साम्बयान् चक्रतुः साम्बयान् चक्रुः साम्बयान् साम्बयान् चकर्थ साम्बयान् चक्रथुः साम्बयान् चक्र साम्बयान् चकार साम्बयान् चकर साम्बयान् चक्रुः साम्बयान् चक्रुम। भुवः अनुप्रयोग साम्बयां बभूव साम्बयां बभूवतुः साम्बयां बभूवुः। मध्यमपुरुषे साम्बयां बभूविथ साम्बयां बभूवत्थुः साम्बयां बभूव साम्बयां बभूव साम्बयां बभूविव साम्बयां बभूविम। ततः असः अनुप्रयोग साम्बयामास साम्बयामासतुः साम्बयामासुः साम्बयामासिथ साम्बयामासथुः साम्बयामास साम्बयामास साम्बयामासिव साम्बयामासिम। लुटि परस्मैपदपक्षे साम्बयिता साम्बयितारौ साम्बयितारः साम्बयितासि साम्बयितास्थः साम्बयितास्था साम्बयितास्मि साम्बयितास्वः साम्बयितास्मः। आत्मनेपदपक्षे साम्बयिता साम्बयितारौ साम्बयितारः साम्बयितासे साम्बयितासाथे साम्बयिताध्वे साम्बयिताहे साम्बयितास्वहे साम्बयितास्महे। ततः लृटि परस्मैपदपक्षे साम्बयिष्यति साम्बयिष्यतः साम्बयिष्यन्ति साम्बयिष्यसि साम्बयिष्यत्थः साम्बयिष्यथ साम्बयिष्यामि साम्बयिष्यावः साम्बयिष्यामः। आत्मनेपदपक्षे साम्बयिष्यते साम्बयिष्येते साम्बयिष्यन्ते साम्बयिष्यसे साम्बयिष्येथे साम्बयिष्यध्वे साम्बयिष्ये साम्बयिष्यावहे साम्बयिष्यामहे। लोटि परस्मैपदपक्षे साम्बयतु साम्बयत्तात् साम्बयतां साम्बयन्तु साम्बय साम्बयत्तात् साम्बयतं साम्बयत साम्बयानि साम्बयाव साम्बयाम। आत्मनेपदपक्षे साम्बयतां साम्बयेतां साम्बयन्तां साम्बयस्व साम्बयेथां साम्बयध्वं साम्बयै साम्बयावहै साम्बयामहै। लङि आत्मनेपदपक्षे असाम्बयत् असाम्बयताम् असाम्बयः असाम्बयतम् असाम्बयत असाम्बयम् असाम्बयाव असाम्बयाम। आत्मनेपदपक्षे असाम्बयत असाम्बयेताम् असाम्बयन्त असाम्बयथाः असाम्बयेथाम् असाम्बयध्वम् असाम्बये असाम्बयावहि असाम्बयामहि। विधिलिङ्गि परस्मैपदपक्षे साम्बयेत् साम्बयेतां साम्बयेयुः साम्बयेः साम्बयेतं साम्बयेत साम्बयेयं साम्बयेव साम्बयेम। आत्मनेपदपक्षे साम्बयेत साम्बयेयातां साम्बयेरन् नैव एवं साम्बयेरन् साम्बयेथाः साम्बयेयाथां साम्बयेध्वं साम्बयेय साम्बयेवहि साम्बयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे साम्ब्यात् साम्ब्यास्तां साम्ब्यासुः साम्ब्याः साम्ब्यास्तं साम्ब्यास्त साम्ब्यासं साम्ब्यास्व साम्ब्यास्म। आत्मनेपदपक्षे साम्बयिषीष्ट साम्बयिषीयास्तां साम्बयिषीरन् साम्बयिषीष्ठाः साम्बयिषीयास्थां साम्बयिषीढ्वं साम्बयिषीय साम्बयिषीवहि साम्बयिषीमहि। ततः लुङि परस्मैपदपक्षे अससाम्बत् अससाम्बत्ताम् अससाम्बन् अससाम्बः अससाम्बतम् अससाम्बत अससाम्बम्
अससाम्बाव अससाम्बाम आत्मनेपदपक्षे अससाम्बत अससाम्बेताम् अससाम्बन्त अससाम्बथाः अससाम्बेथाम् अससाम्बद्धुम् अससाम्बै अससाम्बावहै नैव अससाम्बे अससाम्बावहि अससाम्बामहि एवं खलु इति लुङ्लकारः परस्मैपदे लृङि परस्मैपदपक्षे असाम्बयिष्यत् असाम्बयिष्यताम् असाम्बयिष्यन् असाम्बयिष्यः असाम्बयिष्यतम् असाम्बयिष्यत असाम्बयिष्यम् असाम्बयिष्याव असाम्बयिष्याम आत्मनेपदपक्षे असाम्बयिष्यत असाम्बयिष्येताम् असाम्बयिष्यन्त असाम्बयिष्यथाः असाम्बयिष्येथाम् असाम्बयिष्यध्वम् असाम्बयिष्ये असाम्बयिष्यावहि असाम्बयिष्यामहि इति साम्ब इति अन्यैः केचित् आचार्यैः यथा अयं धातुः पठ्यते तदस्य धातोः अपि सर्वाणि रूपाणि अत्र उक्तानि। इदानीम् अग्रे धातुः भवति भक्ष अदने अदनार्थकः अयं धातुः भवति। तत्र लट्लकारे परस्मैपदपक्षे भक्षयति भक्षयतः भक्षयन्ति भक्षयसि भक्षयथः भक्षयथ भक्षयामि भक्षयावः भक्षयामः आत्मनेपदपक्षे भक्षयते भक्षयेते भक्षयन्ते भक्षयसे भक्षयेथे भक्षयध्वे भक्षये भक्षयावहे भक्षयामहे आशीर्लिङ् नैव अत्र लिट्लकारे परस्मैपदपक्षे भक्षयाञ्चकार भक्षयाञ्चक्रतुः भक्षयाञ्चक्रुः भक्षयान् चक्रुष भक्षयाञ्चकर्थ भक्षयाञ्चक्रतुः भक्षयाञ्चक्र भक्षयाञ्चकार भक्षयाञ्चकर भक्षयाञ्चक्रिव भक्षयाञ्चकृम आत्मनेपदपक्षे भक्षयाञ्चक्रे भक्षयाञ्चक्राते भक्षयाञ्चक्रिरे भक्षयाञ्चक्राथे नैव भक्षयाञ्चकृषे भक्षयाञ्चक्राथे भक्षयाञ्चक्रीड्वे भक्षयाञ्चक्रे भक्षयाञ्चक्रिवहे भक्षयाञ्चक्रिमहे भुवः अनुप्रयोगे भक्षयां बभूव भक्षयां बभूवतुः भक्षयां बभूवुः भक्षयां बभूविथ भक्षयां बभूवथुः भक्षयां बभूव भक्षयां बभूव भक्षयां बभूविव भक्षयां बभूविम असः अनुप्रयोगे भक्षयामास भक्षयामासतुः भक्षयामासुः भक्षयामासिथ भक्षयामासथुः भक्षयामास भक्षयामास भक्षयामासिव भक्षयामासिम लुटि परस्मैपदपक्षे भक्षयिता भक्षयितारो भक्षयितारः भक्षयितासि भक्षयितास्थः भक्षयितास्थः भक्षयितास्मि भक्षयितास्वः भक्षयितास्मः आत्मनेपदपक्षे भक्षयिता भक्षयितारो भक्षयितारः भक्षयितासे भक्षयितासाथे भक्षयिताध्वे भक्षयिताहे भक्षयितास्वहे भक्षयितास्महे ततः लृटि परस्मैपदपक्षे भक्षयिष्यति भक्षयिष्यतः भक्षयिष्यन्ति भक्षयिष्यसि भक्षयिष्यत्थः भक्षयिष्यथ भक्षयिष्यामि भक्षयिष्यावः भक्षयिष्यामः आत्मनेपदपक्षे भक्षयिष्यते भक्षयिष्येते भक्षयिष्यन्ते भक्षयिष्यसे भक्षयिष्येथे भक्षयिष्यध्वे भक्षयिष्ये भक्षयिष्यावहे भक्षयिष्यामहे लोटि परस्मैपदपक्षे भक्षयतु भक्षयतात् भक्षयतां भक्षयन्तु भक्षय भक्षयतात् भक्षयतं भक्षयत भक्षयाणि भक्षयाव भक्षयाम आत्मनेपदपक्षे भक्षयतां भक्षयेतां भक्षयन्तां भक्षयस्व भक्षयेथां भक्षयध्वं भक्षयै भक्षयावहै भक्षयामहै लङि परस्मैपदपक्षे अभक्षयत् अभक्षयेत् अभक्षयत् अभक्षयताम् अभक्षयन् अभक्षयः अभक्षयतम् अभक्षयत अभक्षयम् अभक्षयाव अभक्षयाम आत्मनेपदपक्षे अभक्षयत अभक्षयेताम् अभक्षयन्त अभक्षयथाः अभक्षयेथाम् अभक्षयध्वम् अभक्षये अभक्षयावहि अभक्षयामहि विधिलिङ्गि परस्मैपदपक्षे भक्षयेत् भक्षयेत् भक्षयेतां भक्षयेयुः भक्षयेः भक्षयेतं भक्षयेत भक्षयेयं भक्षयेव भक्षयेम आत्मनेपदपक्षे भक्षयेत भक्षयेयातां भक्षये रन् भक्षयेथाः भक्षयेयाथां भक्षयेध्वं भक्षयेय भक्षयेवहि भक्षयेमहि आशीलिङ्गि परस्मैपदपक्षे पक्षे भक्ष्यात् भक्ष्यास्तां भक्ष्यासुः भक्ष्याः भक्ष्यास्तं भक्ष्यास्त भक्ष्यासं भक्ष्यासु भक्ष्यास्म आत्मनेपदपक्षे भक्षयिषीष्ट भक्षयिषीयास्तां भक्षयिषीरन् भक्षयिषीष्ठाः भक्षयिषीयास्तां भक्षयिषीध्वं भक्षयिषीय भक्षयिषीवहि भक्षयिषीमहि लुङि परस्मैपदपक्षे अबभक्षत् अबभक्षताम् अबभक्षन् अबभक्षः अबभक्षतम् अबभक्षत अबभक्षम् अबभक्षाव अबभक्षाम आत्मनेपदपक्षे अबभक्षत अबभक्षेताम् अबभक्षन्त अबभक्षथाः अबभक्षेथाम् अबभक्षध्वम् अबभक्षे अबभक्षावहि अबभक्षामहि लृङि परस्मैपदपक्षे
अभक्षयिष्यत् अभक्षयिष्यताम् अभक्षयिष्यन् अभक्षयिष्यः अभक्षयिष्यत्तम् अभक्षयिष्यत अभक्षयिष्यम् अभक्षयिष्याव अभक्षयिष्याम आत्मनेपदपक्षे अभक्षयिष्यत अभक्षयिष्येताम् अभक्षयिष्यन्त अभक्षयिष्यथाः अभक्षयिष्येथाम् अभक्षयिष्यध्वम् अभक्षयिष्ये अभक्षयिष्यावहि अभक्षयिष्यामहि इति इमानि रूपाणि भक्षधातोः भवन्ति। अग्रिमं धातुमादाय अग्रिमे पाठे पुनः उपस्थिताः भवामः। अद्यतनपाठः अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च। चुरादिप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः एषः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।